नमस्कारः महोदय। वार्तावली कार्यक्रमे भवतः हार्दिकं स्वागतं करोमि। धन्यवाद। महोदय, सर्वादौ प्रष्टुमिच्छामि यत् भवान् 23 वर्षेभ्यः जैनदर्शनस्य अध्ययन अध्यापने संलग्नः अस्ति। तावत् जैनदर्शनस्य अध्ययनाध्यापनपरा एषा ज्ञानयात्रा भवतः कथं समारब्धा? परंपरातः जैन दर्शनं प्राप्त। मम पितुः आचार्य फूलचंद्र जैन प्रेमी महाभागाः संपूर्णानंद संस्कृत विश्वविद्यालये जैन दर्शन विभागस्य अध्यक्षः अभवत्। सम्प्रति निवृत्तः। मम माता अपि जैन दर्शनस्य विदुषी अस्ति। सापि विश्वविद्यालये अध्यापति स्म। काश्यां बहवः जैन विद्वांसः आसन्। यथा पंडित कैलाश चंद्र शास्त्रिणः, पंडित फूलचंद शास्त्रिणः इत्यादयः। एतेषां सर्वेषां महान् विदुषः। सः बाल्यकालात् एव मम संगति आसीत्। मम प्रारंभिक अध्ययनं काशीनगरे अभवत्। तदनन्तरं राजस्थाने उच्चशिक्षां प्राप्तवान्। अस्तु महोदय, तावत् मम अग्रिमः प्रश्नः अस्ति यत् जैनदर्शनम् अहिंसात्मकदर्शनत्वेन प्रसिद्धम् अस्ति। वास्तविकं तथ्यम् एतदस्ति यत् सामान्यजीवने वास्तविकजीवने कथञ्चित् जीवहत्या तु भवत्येव। एतस्मिन् विषये जनमानसः अतीव दुविधाम् अनुभवति। एतस्मिन् विषये भवान् किं कथयति? जैन दर्शने यावत् अहिंसा विस्तृत सूक्ष्म गहन रूपेण विवेचिता, तावत् व्यावहारिक रूपत्वम् अपि प्रदत्तम्। अतः सर्वप्रथमं हिंसायाः स्वरूपं प्रकटीकृतं चत्वारसूत्रे आचार्य उमास्वामी महोदय लिखितं प्रमत्त योगात् प्राणव्यपरोपणं हिंसा। अर्थात प्रमाद योग परिणति सद्भावात् कस्यापि जीवस्य घातो बधो वा हिंसा, तथा च हिंसा परित्याग एव अहिंसा भवति। क्रोध मान माया लोभादि कषायुक्तः रागादि भाव सहितश्च परिणामः प्रमादः इति। एतैः प्रमादैः सह मनोवचन कायानां काभिः प्रवृत्तिभिः क्रियाभिर्वा स्वस्य परस्य वा द्रव्य प्राणान् भाव प्राणान् वा घातनं पीडनं वा हिंसा भवति। तद विरतिः इति अहिंसा। आचार्य अमृतचंद्र महोदय पुरुषार्थ सिद्धिउपाय ग्रंथे अहिंसाया बहु सूक्ष्म चिंतनं ते कृतवन्तः। ते उक्तवन्तः अप्रादुर्भावा खलु रागादीनां भवत्य हिंसेति तेषां मेवोत्पत्तिर्हिंसेति जिनागमस्य संक्षेपः। अर्थात आत्मनि रागद्वेष भावाः यदा आविर्भवन्ति तदा हिंसा भवति। यदि आत्मनि रागद्वेष भावाः न सन्ति तदा हिंसा न भवति इति आध्यात्मिक सूक्ष्म व्याख्या तेषाम् उक्तवन्तः। इति अहम् एकं दृष्टान्तं श्रावयामि। अस्तु। एकदा प्रधान शिष्यः आसीत् गौतमः महावीरस्य। एकदा प्रधान शिष्यः सः गौतमः भगवतो महावीरम् अपृच्छत्, भो कथं गमनं, कथं उपदिष्टं, कथं निद्रां, कथं खादितव्यं, यथा पापेन न बध्यते। स प्राकृत भाषायाम् उक्तं, कथं चिरे, कथं चिट्ठे, कथम आसे, कथं सये, कथं बुज्झेज्य भासेज्य, कथं पावं न बज्झे। तदा ते उक्तवन्तः अस्मिन् अस्ति समाधानं। ते उक्तवन्तः यतनेन गमनं, यतनेन उपविष्टं, यतनेन निद्रां, यतनेन खादितव्यम् एवं पापेन न बाध्यते। जदं चिरे, जदं चिट्ठे, जदमासे, जदं सये, जयं भुज्येज्य भासेज्य एवं पावं न बध्यते। बहु उदार भावना अहिंसा विषये भगवतो महावीरः उक्तवन्तः। ते सर्वेषु मैत्रीषु सर्वेषु मैत्रीं गुणिषु प्रमोदम् इति उक्तम्। अक्लिष्टेषु जीवेषु कृपाप्रत्वं माध्यस्थ भावं विपरीत वृत्तौ सदा ममात्मा विदधातु देवः। बहवः प्रयोग रूपेण तत्र हिंसा अहिंसा एक व्रतमस्ति। ये साधवः सन्ति ते अहिंसा महाव्रतानां पालनं कुर्वन्ति। किन्तु ये गृहस्थाः सन्ति अस्माकं सदृशं, ते अणुव्रत रूपेण पालयन्ति। संपूर्ण अहिंसा व्रतं ते पालितुं न शक्नुवन्ति इति ते वदन्ति। अतः ते चत्वारः विभागाः हिंसायाः कृतवन्तः। अत्र विशेषतव्य ध्यातव्य भवान्, प्रत्येकस्य श्रावकस्य कर्तव्य अस्ति यत् तेन एतादृशी आजीविका स्वीकर्तव्या येन हिंसा लोकनिंदा धर्म विरोधो न स्यात्।
अतएव भगवतो महावीरः व्यवहारिक अहिंसा सिद्धांत नाय कल्याणाय ते दत्तवन्तः। अस्तु महोदय, ध्यान योग विषये वयं सर्वे एव जानीमः। जैन धर्मे तत्र जैन योगः, जैन ध्यानम्, आतति प्रबन्धनादिकं किं विशिष्टं तत्र खलु भवति? एतत् सर्वं कथं क्रियते? अथ जैन योग ध्यान आतति प्रबन्धनादिभिः कथं लाभः भवितुं शक्नोति? जैन परंपरायाम् आदिकालतः योग परंपरा विद्यते। एतत् महत्वपूर्णं प्रमाणम् इममस्ति कि पुरातात्विक प्रमाणानि ये उपलभ्यन्ते तत्र सर्वासु या मूर्तयः जैन परंपरायां मिलति स खड्गासन रूपेण मिलति या पद्मासन रूपेण मिलति। अन्य कोऽपि आसनं ते न स्वीकुर्वन्ति। अतः ध्यान योगस्य परंपरा जैन परंपरायां प्राचीन कालादेव अस्ति। जैनाचार्याः लिखितवन्तः योग विषयोपरि तत्र आदामे संवरो योगो इति अस्ति। योगस्य लक्षणं योगश्चित्तवृत्ति निरोधः इति पतंजलि योगेन प्रतिपादितम्। अत्रापि आदामे संवरो योगो और ध्यानस्य अपि लक्षणं जैन परंपरायाम् अस्ति। तत्त्वार सूत्र ग्रंथे, द्रव्य संग्रह ग्रंथे अस्ति, तथा बहूनि शास्त्राणि लिखितवन्तः आचार्यैः योग परंपरायां योग विषयोपरि। भवता भारत प्रशासन पक्षतः आयोजितेषु सम्मेलनेषु तत्र जैन दर्शनस्य, जैन विचारधारायाः प्रतिनिधित्वं समाचरितम् अस्ति। तत्र ज्ञातुम् इच्छामि यत् विदेशेषु निवसतां जनानां मनसि जैन विचारधारायाः कथं प्रभावः, प्रतिक्रिया वा दृश्यते? जैन परंपरा विदेशेषुपि विद्यन्ते। तत्र 50 शताधिकं विश्वविद्यालयेषु विशिष्ट रूपेण जैन विभागः, जैन दर्शन विभागः, तत्र जैन अध्ययन केन्द्रं प्रचलन्ति। तथा बहवः विद्यार्थिनः तत्र पठन्ति, तथा च बहवः अध्यापकाः तत्र पाठयन्ति। अनुसंधान कार्यं, पाण्डुलिपि संपादन कार्यं तत्र चलन्ति। तर्हि तत्र कथं प्रतिक्रियां पश्यति जनानां? विदेशेषुपि ये वैदेशिकाः सन्ति ते बहु रुचिपूर्वकं ते शृण्वन्ति कीदृशः जैनदर्शनस्य अनेकान्तवादः अस्ति, स्याद्वादः अस्ति, अहिंसा सिद्धान्तः अस्ति। तथा च शाकाहारस्य बहु प्रभावः तत्र बहवः विदेशेषु छात्रेषु तथा विश्वविद्यालयेषु शाकाहारस्य, भगवत महावीरस्य शाकाहारस्य बहु प्रभावः तत्र वर्तते। मांसभक्षणं तु अस्माकं परंपरा नास्ति। अस्माकं भारतीय परंपरायामपि मूलभूत परंपरा शाकाहार परंपरा अस्ति। तथा पर जीव घातनम् इति पापं सर्वत्र इति प्रतिपादितम्। अस्तु महोदय, मम अन्तिमः प्रश्नः महावीर जयन्ती सम्बद्धः अस्ति। तत्र वयं महावीर जन्म कल्याण उत्सवायोजनस्य किं माहात्म्यम् इति ज्ञातुम् इच्छामि। ततः अनन्तरं च जैन दर्शनस्य सः कः सन्देशः भविष्यति यः भवान् युवभ्यः अत्र प्रदातुम् इच्छति? बहु सम्यक्। इदानीम् 21 दिनाङ्के अप्रैल मासे भगवतो महावीर जन्म कल्याण महोत्सवः भविष्यति। तथा च इदानीं निर्वाणस्य 5,000,500 इति निर्वाण महोत्सव वर्षः अपि इदानीं प्रचलति। युवभ्यः भगवतो महावीरो सप्तव्यसनानां त्यागस्य उपदेशो दत्तवन्तः। द्यूतमांस स्तुरावेश्या खेट चौर्य परांगनाः महापापानि सप्तेति व्यसनानि त्यजेत् बुधः। किमस्ति एते सप्त व्यसनानि सन्ति। तो जीवने एतद् बहु विनाशकारकः। प्रथममस्ति द्यूतक्रीडा। वर्तमान आधुनिक युगे इंटरनेट माध्यमेन युवानः बैटिंग इत्यादि द्यूतं क्रीडन्ति। ते सर्वधनं नाशयन्ति। अन्यमस्ति मांसभक्षणम्। मांसभक्षणम् अपि एकं व्यसनम् इति भगवतो महावीर प्रतिपादितम्। मांसभक्षणे मनसि सदैव हिंसा भावना चलति, अतएव मानसिक दुःखं भवति। अन्यमस्ति तृतीयं सुरापानं, तस्य त्यागः अपि आवश्यकः। चतुर्थम् अस्ति वेश्यागमनं, बहु पापकारकम् अस्ति इयं। तथा च परिवारनाशकम् अपि अस्ति। अतः
वेश्यागमनमपि व्यसनमस्ति। पञ्चमस्ति आखेटम्। आधुनिक युगे वर्चुअल गेमिंग माध्यमेन अपि आखेट क्रीडा भवति। अत्यंत भावहिंसा पापं च ते बन्धयन्ति। अन्यमस्ति चौर्यकर्मः। भ्रष्टाचारस्य मूलमस्ति चौर्यकर्म। सत्यम्। अन्यमस्ति सप्तमस्ति पर स्त्री सेवनम्। आधुनिक युगे विवाहेतर सम्बन्धः बहु प्रचलिताः सन्ति। बहु विशाला समस्या अस्ति इदानीं। परिवारस्य सुखस्य नाशः भवति, अशान्ति भवति। अतएव भगवतो महावीराः युवभ्यः सुखजीवनाय सप्तव्यसनानां त्यागस्य उपदेशो दत्तवन्तः। तर्हि सप्तव्यसनानाम् अस्माकं दर्शकाः अवश्यमेव अनुपालनं करिष्यन्ति। वार्तावली कार्यक्रमाय भवता समयः प्रदत्तः, समयः कल्पितः। जैनदर्शनस्य विषये भवता अत्र सविस्तरं अस्माकं दर्शकानां कृते ज्ञापितः। तदर्थं भवते भूरिशः धन्यवादाः। नमस्कारः। धन्यवादः।